हरि हरि गोविन्द श्री हरि हरि गोविन्द हरि काचिद्भाति वथंसकोत्पलमयी कल्याणताटङ्कसत् प्राकाराश्रितकर्णदिष्ण्यनिहिता प्रायः शतग्निरमे तत्रत्नाग्निरुचारुणः स्मृतिभुवा तस्या मुखात् प्रेर्यते लोलम्बाय स गोलकः प्रणयिनो दुर्मानवर्मार्तनः कंसाराते चाटुमाद्विजरैस्ते कर्णौ पूर्णावर्णवेन्द्रस्य कन्ये जानन्तस्तत्सन्निधौ चञ्चरीकाः चञ्चूर्यन्ते नोत्पलं तत्र हेतुः ग्रस्तवतं सकुवलयं दृग्युगम् उपगूजतलिरवं मिषाद्ते मत्वसुचोर इहेति प्रवदति किल कर्णपत्रमित्राय इमामवामां श्रुतिमिन्दिरे तव स्तुवन्ति सन्तः स्मृतिजन्मकारणम् शिरस्य मुष्या सुमनोभिरञ्जिते चकास्ति दृश्चिर्जगतामधीशितुः तव त्विदीया श्रुतिरुच्चकैरसौ अनङ्गभावानुगुणा गुणाम्बुधे वशे निधायै नमशेषशेषिणम् करोति मातस्तव कर्मकारकम् दिव्यत्कर्ण सुवर्ण कुण्डलमये दीप्ताग्निकुण्डे ज्वलत् रत्नाङ्गारगणे हरे धृतिमयीं हूत्वाहुतिं तावके भृङ्गाद्वर्ग्युरनङ्गदीक्षितवृतो जङ्गारमन्त्रान् जपन् वाराशेर्दुहितः प्रदक्षिणविधिं वारान् विदत्ते बहून् देवानां मधुरं स्वतस्तुतिवचो देवि स्वतो सुन्दरम् मातृक्बालकजल्पितं च जगति मातः श्रुतियाति ते तत्राद्युं ततवस्तमेव चरमं तत्तुल्यतां गाहते मुक्तं शक्तिषु मौक्तिकं गणपयो मुक्ता तु नैवान्यता स्फुरन्मुक्ता कान्ति स्फुटसलिलमग्र्यारुणमणि प्रभाकल्हाराढ्यं प्रियनयनमीनैकशरणं हताशेषक्लान्तिं हरिदुपलनीलोत्पलगनं तटाकं ताटङ्कान्तरमुषसि सेवे तव रमे सुवर्णताटङ्कमुनिश्रुतौ स्थिरः प्रपन्नमुक्ताभ्यदयोदयोधदे प्रकाशितार्चिः सरणिः प्रिये हरेः चकास्तिते चक्रधराभिनन्दितः तिलप्रसूनं तुलयद्यसौ जगत् सवित्रिना सा तव सारसालये तदञ्जलोधञ्जि तुषारविप्रुषा समानतामेदि तदग्रमौक्तिकम् नासा तवासौ नववंशवल्ली कासारजावासिनि कात्रशङ्खा प्रलम्बते तत्र यदम्बमुक्ता पलम्बतेदं गलितं हि तस्याः श्रीरास्य कान्तिजलधौ स विभाति नासा सेतुस्तवाद्भुतगतिः कलनेन यस्य नाथः समेति न विदेह जयान्वयं ह लङ्केशपाशकलनात् अभयादधैर्यः भ्रूसूत्राभ्याम् ऊर्ध्वमाबध्यमिन्वन् नासा वंशस्तम्भम् अम्बोदिजेते तत्र स्थित्वा ताण्डवं संविधत्ते चित्रक्रीडां चित्तभूनाट्यजीवी दिव्यं दधाति नवचम्पकमम्भगन्धं त्वत्क्राणजन्मनि तदेव सुधाब्धिकण्ये गृह्णाति ते बहुविधं कृतिनो ददान जन्मान्तरे समधिकं विभवं लभन्ते मदनजननि नासा मौक्तिकं वेद्मि मल्ली मुकुलमिति सुगन्धि श्वासमन्दानिलेन तदुपरि यदजस्रं तद्विकासप्रतीक्षम् दृगलियुगलमेतद्दृश्यते सावधानम् हसितरुचिसितांशुकं वसाना श्वसितसमीरनटेन नाट्यमाना जनयति जननि त्वदीयनासा मणिगणिका मधुसूदनस्य मोदम् मुखविदुमधुरा अधरोश्च सन्ध्या परिसरसीम्नि हरिप्रिये भवत्याः भजति जननि नासिकाग्रमुक्ता फलमिह दारमुदारतारलीलाम्
स्वरिपुरधभिया विविक्षुना सा बिलमिव मौक्तिकमेतदग्रलग्नम् सरसिजसदने निजप्रतीप श्वसितनिवारितमम्बकम्पमेति भवती स्मितचन्द्रिकारमे भवती सुन्दरदन्तरश्मिभिः भवती यमकिञ्चनस्य मे भवति व्रातपकेतशान्तये हसितं भवदीयमाध्यवर्णं जगदेतज्जननि स्वरूपगत्या विददे विदुपादजातमैत्री मतिमन्दस्य किलोचितादराप्तिः मनोजमातस्तव मन्दहासं मन्ये मधुध्वंसन कीर्तिभासं विसृत्वरं त्वत् रसनाग्रवृत्तेः वाग्देवताया वपुरं शपूरम् नासोरुमौक्तिकघृणी द्विगुणीकृतेन हासोदयेन हसता सुषुमां हिमांशोः हा हन्त सुन्दरि तवाधरबन्धुजीव पद्मे परिस्फुटम् अटीकतपाटलत्वम् बालेन्दुकान्तिरिव पश्चिमसान्ध्यरागे पद्मालये स्फटिकभा इव पद्मरागे प्रत्यघ्रपुष्पसुषमेव च पल्लवाग्रे भाति स्मितद्युतिरसावदरे भवत्याः स्वाद्वी सुधा स्मितमिषेण सुधाब्धिकन्ये प्रत्यक्षतस्त्वदरे परिदृश्यतेऽसौ सिक्ता यया तव सदा स्वदते चटुक्तिः मातः शुभाय मनसे मधुवैरिणोऽपि मृत्विकेयं न खलु भजते मृत्विकाराद्विशेषम् मन्ये पूरं मलिनमलिनामाकरन्तम् मातर्नैवा कलयति सिता माधुरी साधुरीतिम् हन्ता हन्तां तव सुवचने भाति मोचा मुमोच कृत्वा वाचां रसमसदृशं हन्त पुण्ड्रेक्षवस्ते मूढं मध्ये जठरकुहरं पाटवादूटवन्तः तं कृच्छ्रात्ते ददति च पुनर्दारिता दारुयन्त्रैः मातर्देयं स्वयमददतां मर्दनं मार्दवाय अभ्यातञ्च क्षीरिदिम् इन्दोरमृतौगैः आमत्यैनं देवि मथा चेक्षुमयेन तस्माद्देवै यत्युपनीतं नवनीतं तिक्तीकुर्यात् उक्तिरियं ते ददपि श्रीः मातः समस्तजगतामसि माधवित्वं मन्ये तवाधरदलं मृदुलं प्रवालं दन्तावलिं सुमनसां ततिमुल्लिकामि स्वाधूनि वेद्मि च मधूनि सुभाषितानि मातर्भवन्मुखमयूक सुधाब्धिमध्ये बिम्बादरामृतमभूत् वचनामृतं च आद्यं तयो पिबति सादरमाननेन स्तोत्रद्वयेन चरमं परमः पुमांसः परिहृतभवशब्दा भारती तावकीना परिहसतु निकामं कालकण्ठाभिलापम् श्रुतिपथमधुरेयं सिन्धुकन्ये कथं वा शुकमुखपणितीनां दोषमाविष्करोति असंकोचां मोचा मधुरिम मधोन्मोचन विधौ अनीचां ते वाचामहरहरहं नौमि लहरीम् उदूहेयां श्रोतुं कुतुकमुददेः पुत्री ददति श्रुतिभावं चक्षु श्रुतिपतिदृशां विंशतिशती पर्यायः शर्कराया प्रतिकृतिरमृतस्रोतसां तादृशानां साक्षी गोक्षीरभूम्नां सुरतरुसुमनो माक्षिकानां विकारः पुण्ड्रेक्षूणां प्रणाली परिणतिरतुला नालिकेरोदकानां सोऽयं नालीकगेहे जयति तव वचः सम्पदां सम्प्रदायः सुता सुधाब्धे सहजा सुधांशोः मातः प्रिया त्वं मधुराधिपस्य तथा विधायास्तव केणुवीचिम् आचान्तमोचां प्रवदन्ति वाचाम् द्राक्षालिरादौ किल रूपयुक्ता मध्येदिकेक्षु प्रभवासिता च हास्यासुधाप्यग्रजनोपयुक्ता
स्वादौ रमे जाग्रदि वाग्रसेते निस्सारवंश जठरे न्यविशन्त हन्त दन्तद्युतिप्रतिभटास्तव मौक्तिकौगाः मातर्द्विज व्रजविरोधितया स्थितानां मातङ्गमौलिकलनापुचितैव तेषाम् रमेरसज्ञाञ्चल शारदाया रदावलीते रमणीयरूपा मधुप्रतीक्षेऽपि मनोनुकूले मन्दारमालेव शुभा विभाति प्रकाशते सज्जगणागमे त्वयि प्रगल्भशोभोदयिनी रदावलिः रमे मुकुन्देन किलामुना धृता द्युतिर्यदीया सहसोन्मिषन्मुदा आप्तीकृतानाममुकेन हार्दान् सदा मुकुन्देन सदा धृतानां शुचिद्विजानां ननु तावकानां मुक्ताकृतिर्विश्वसवित्रियुक्ता हन्तारस्तमसां दिशन्तु कमले दन्तामुदं तावकाः एषुद्धाम जपा सदृक्षरसना चायोपरक्तां शुशु उच्चैर्पक्त्रिमदाडिमभ्रमवशात् उद्भित्सुकेलीशुक प्रत्यावर्तनकेदनिस्सहतया पाणिर्विशेषारुणः कन्ये सिन्धोः कापि मृद्वी सुहृद्याम् दद्याद्विद्याम् त्वद्रसज्ञा मनोज्ञा यत्र व्यक्तो रक्तिमावक्तिमातः वाचाम् देव्या नित्यनृत्ताभिघातम् प्रह्वा जिह्वाम् तव तु शरणी कुर्महे शर्म हेतुम् रागादाघां स्युपचितवतो रक्षितुम् या रमेणः वारं वारं वृषगिरिपते कोपलोपानुरूपाः सूक्तिरुक्त्वा नियतमयते शोणिमानं श्रमेण कंसद्विषो महिषिकानन चन्द्रिकेति दोषं विहाय रसनामवनात्मिकां ते प्राप्तापि पद्मजवतुर्वनजौकसस्ते सङ्गादिवादिकवनस्थितिमेति भूयः अभ्यर्चताम् अनघवाङ्मय सारदाया रूपं रुचा तुलितशारदनीरदायाः वन्दी भवत्प्रथिततुम्बुरुनारदायाः वन्दे तवाम्बरसनाञ्जलशारदायाः मुकुन्दकान्ते मुखपद्मकान्तेः तवाधरोऽयं तरुणातपो वा आनन्दकल्यावसरे मुरारेः आविर्भवत् प्रागरुणोदयो वा बिम्बोष्टयोः पृथगवस्थितयोः कदाचित् सन्धौ कृते जननि साधुपदे निविष्टैः ओष्ठस्तवैष वितरन् निजमुख्यवर्णम् बिम्बाय लुम्पति च तस्य जगन्यवर्णम् वैकुण्ठकान्ते वचनाधरौ द्वौ वक्त्रे तवास्ताममृतावतारौ आद्ये तु वर्णः शुकलालितोऽभूत् अन्त्येः पुनः किं शुकलालनीयः रागावनेरपि तवाधरजीवकस्य राजीववासिनि निराकृतपल्लवस्य अच्छैर्द्विजै परिचयात् अमृतस्य रीतिम् आरोहतः समुचितो अरुणबिम्बभेदः तव रदवसने गुणोत्तरेऽस्मिन् अदरपदस्य विरोधिलक्षणैव अमृतकृदपि माधवो मुनीनाम् अमृतमुपैतुम् अमुं निषेवते यत् हरिगृहिणि हरिद्रालिप्तया शम्पयाते तनुमतनुत वेदास्तप्तकार्तस्वराभाम् अधरमत च तत्रापि अम्बलिम्पन् सुधौगैः अनयधननिमानं शोणिमानं किमेनम् प्रायस्ते जगदम्बचुम्बनविधौ बिम्बाधरालम्बनम् सङ्क्रान्तं मधुनन्दनन्दनमुखे सङ्गीतकाले पुनः तस्माद्वेणुमवाप तत्कदरसा स्वादितधादित्सया वंशान् कृष्णपुरन्द्रिरन्ध्रयदि किं तद्वंशजाता नलिः हरि हरि गोविन्द श्री हरि हरि गोविन्द